श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्। तस्मादुत्तिष्ठ कौन्तेय युज्याय कृच निश्चयः। सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युज्याय युज्यस्व नैवं पापमवाप्स्यसि। एषा ते विहिता साङ्ख्ये बुद्धयो व्यवसायिनः। यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवातलतः पार्थ नान्यदस्तीति वादिनः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुः मा